पञ्चविंशः सर्ग सीता विषादः। अथ तासां वदन्तीनां परुषं दारुणं बहु राक्षसीनाम् असौम्यानां रुरोध जनकात्मजा। सा स्नापयन्ती विपुलौ तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति। सा वेपमाना पतिता प्रवाते कदलीयता राक्षसीनां भयत्रस्ता विवर्णवदनाभवत्। तस्याः सा दीर्घविपुला वेपन्त्या सीतया तदा ददृशे कम्पिनी वेणीव्याधिव परिसर्पति। एवमुक्ता तु वैदेही राक्षसी भैर्मनस्विनी उवाच परिमत्रस्था बाष्पगद्गदया गिरा। न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खारतमां सर्वा न करिष्यामि वो वचः। सा निःश्वसन्ती दुःखार्ता शोकापहतचेतना आहता व्यसृजदश्रूणि मैथिली विललापः। लोकप्रवादः सत्योऽयं पण्डितैः समुदाहृतः अकाले दुर्लभो मृत्युः स्त्रिया वा पुरुषस्य वा। यत्राहमेवं क्रूराभिराक्षसीभिर्हार्दिता जीवामि हीना रामेण भूतमपि दुःखिता। सा राक्षसी मध्य गता सीता सुरसुतोपमा न शर्म लेभे दुःखास्था रावणेन च तर्जिता। वेपते स्मादिकं सीता विशन्ति वाङ्गमात्मनः वने यूत परिभ्रष्टा मृगी कोकैरिवार्दिता। सा स्वशोकस्य विपुलां शाखामालम्ब्य पुष्पितां चिन्तयामास शोकेन भर्तारं भग्नमानसा। हा रामेति च दुःखाताः पुनः लक्ष्मणेति च हा श्वश्रु मम कौसल्ये हा सुमित्रेति भामिनी। एषाल्पपुण्या कृपणा विनशिष्याम्यनाथवत् समुद्रमध्ये नौः पूर्णा वायुवेगैरिवाहता। भर्तारं तमपश्यन्ति राक्षसी वशमागता सीदामि खलु शोकेन कूलं तोयहतं यथा। तं पद्मदलपत्राक्षं सिंहविक्रान्तगामिनं धन्या पश्यन्ति मे नाथं कृतज्ञं प्रियवादिनं। सर्वथा तेन हीनाया रामेण विदितात्मना तीक्ष्णं विषमिवास्वाद्य दुर्लभं मम जीवितम्। कीदृशं तु मया पापं पुरा जन्मान्तरे कृतं येनेदं प्राप्यते दुःखं मया घोरं तु दारुणं। जीवितं त्यक्तुमिच्छामि शोकेन महतावृता राक्षसीभिश्च रक्ष्यन्त्या रामो नासाद्यते मया। दिगस्तु खलु मानुष्यं दिगस्तु परवश्यतां न शक्यं तत्परित्यक्तुम् आत्मच्छन्देन जीवितम्। इति श्रीमद् रामायणे सुन्दरकाण्डे पञ्चविंशः सर्गः। षड्विंशः सर्गः आत्महत्या निश्चयः। प्रसक्ताश्रुमुखीत्येवं ब्रुवन्ति जनकात्मजा अधो मुखमुखी बाला विलप्तोमुपचक्रमे। उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति उपावृत्ता किशोरीव विवेष्टन्ति महीतले। राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमत्याः मानीताक्रोशति बलात्। राक्षसी वशमापन्ना भत्स्यमानासु दारुणं चिन्तयन्ति सुदुःखार्ता नाहं जीवितुमुत्सहे न हि मे जीवितेरर्थो नैवार्थैर्न च भूषणैः। वसन्त्या राक्षसी मध्ये विना रामं महारथम् अश्मसारमिदं नूनम् अथवाप्यजरामरम्। हृदयं मम येनेदं न दुःखेनावशीर्यते गिं मामनार्यामसतीं याहं तेन विना कृता। मुहूर्तमपि रक्षामि जीवितं पापजीविता का च मे जीविते श्रद्धा सुखे वा तं प्रियं विना। भर्तारं सागरान्ताया वसुधायाः प्रियं वदं विद्यतां भक्ष्यतां वापि शरीरं विसृजाम्यहं न चाप्यहं चिरं दुःखं सहेयं प्रियवर्जिता। चरणेनापि सव्येन न स्पृशेयं निशाचरं रावणं किं पुनरहं कामयेयं विगर्हितं। प्रत्याख्यानं न जानाति नात्मानं नात्मनः कुलं यो नृशं स्वभावेन मां प्रार्थयितुमिच्छति
छिन्ना भिन्ना प्रभिन्ना वा दीप्ते वाग्नौ प्रदीपिता रावणं नोपतिष्ठेयं किं प्रलापेन वश्चिरम् ख्यातः प्राज्ञः कृतज्ञश्च सानुक्रोशश्च राघवः सद्वृत्तो निरनुक्रोशः शङ्के मद्भाग्य संक्षयात् राक्षसानां जनस्थाने सहस्राणि चतुर्दश येनैकेन निरस्तानि स मां किं नाभिपद्यते निरुद्धा रावणेनाहमल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणं हन्तुमाहवे विरोधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः स मां किं नाभिपद्यते कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शन न तु राघवबाणानां गतिरोधो भविष्यति किं नु तत्कारणं येन रामो दृढपराक्रमः रक्षसापहृतं भार्यामिष्टां नाभ्यवपद्यते इहस्तां मां न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी दर्शनं मर्शयिष्यति ऋतेति योऽपि गत्वा मां राघवाय निवेदयेत् गृध्रराजोऽपि सरणे रावणेन निपातितः कृतं कर्म महत्तेन मां तथा अभ्यवपद्यता तिष्ठता रावणद्वन्द्वे वृद्धेनापि जटायुषा यदि मामिह जानीयाद्वर्तमानां स राघवः अद्य बाणैरभिक्रुद्धः कुर्याल्लोकमराक्षसं निर्दहेच्च धमेच्च पुरीं लङ्कां शोषयेच्च महोदधिम् रावणस्य च नीचस्य कीर्तिं नाम च नाशयेत् ततो निहतनाथानां राक्षसीनां गृहे गृहे यथाहमेवं रुदति तथा भूयो न संशयः अन्विष्य रक्षसां लङ्कां कुर्याद्रामस लक्ष्मणः न हि ताभ्यां रिपुर्दृष्टः मुहूर्तमपि जीवति।